श्री परमात्मने नमः। ॐ श्री परमात्मने नमः। अथ षोडशोऽध्यायः। अथ षोडशोऽध्यायः। दैवासुरसम्पद्विभागयोगः। दैवासुरसम्पद्विभागयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। अभयं सत्त्वसंशुद्धिः। अभयं सत्त्वसंशुद्धिः। ज्ञानयोगव्यवस्थितिः। ज्ञानयोगव्यवस्थितिः। दानं दमश्च यज्ञश्च। दानं दमश्च यज्ञश्च। स्वाध्यायस्तपार्जवम्। स्वाध्यायस्तप आर्जवम्। अहिंसा सत्यमक्रोधः। अहिंसा सत्यमक्रोधः। त्यागशान्तिरपैशुनम्। त्यागशान्तिरपैशुनम्। दया भूतेष्वलोलुप्त्वम्। दया भूतेष्वलोलुप्त्वम्। मार्दवं ह्रीरचापलम्। मार्दवं ह्रीरचापलम्। तेजः क्षमाधृतिशौचम्। तेजः क्षमाधृतिशौचम्। अद्रोहो नातिमानिता। अद्रोहो नातिमानिता। भवन्ति सम्पदं दैवीम्। भवन्ति सम्पदं दैवीम्। अभिजातस्य भारत। अभिजातस्य भारत। दम्भो दर्पोऽभिमानश्च। दम्भो दर्पोऽभिमानश्च। क्रोधः पारुष्यमेव च। क्रोधः पारुष्यमेव च। अज्ञानं चाभिजातस्य। अज्ञानं चाभिजातस्य। पार्थसंपदमासुरीम्। पार्थसंपदमासुरीम्। दैवी सम्पद्विमोक्षाय। दैवी सम्पद्विमोक्षाय। निबन्धायासुरीमता। निबन्धायासुरीमता। माशु च सम्पदं दैवीम्। माशु च सम्पदं दैवीम्। अभिजातोऽसि पाण्डव। अभिजातोऽसि पाण्डव। द्वौ भूतसर्गौ लोकेऽस्मिन्। द्वौ भूतसर्गौ लोकेऽस्मिन्। दैव आसुर एव च। दैव आसुर एव च। दैवो विस्तरशः प्रोक्तः। दैवो विस्तरशः प्रोक्तः। आसुरं पार्थ मे शृणु। आसुरं पार्थ मे शृणु। प्रवृत्तिञ्च निवृत्तिञ्च। प्रवृत्तिञ्च निवृत्तिञ्च। जनान विदुरासुराः। जनान विदुरासुराः। न शौचं नापि चाचारः। न शौचं नापि चाचारः। न सत्यं तेषु विद्यते। न सत्यं तेषु विद्यते। असत्यमप्रतिष्ठन्ते। असत्यमप्रतिष्ठन्ते। जगदाहुरनीश्वरम्। जगदाहुरनीश्वरम्। अपरस्परसम्भूतम्। अपरस्परसम्भूतम्। किमन्यत्कामहैतुकम्। किमन्यत्कामहैतुकम्। एतान् दृष्टिमवष्टभ्य। एतान् दृष्टिमवष्टभ्य।
नष्टात्मानोल्पबुद्धयः नष्टात्मानोल्पबुद्धयः प्रभवन्त्युग्रकर्माणः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरम् काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्राहान् मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयाञ्च चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः कामोपभोगपरमाः एतावदिति निश्चिताः एतावदिति निश्चिताः आशापाशशतैर्बद्धाः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् अन्यायेनार्थसञ्चयान् इदमद्यमया लब्धम् इदमद्यमया लब्धम् इमं प्राप्स्ये मनोरथम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे इदमस्तीदमपि मे भविष्यति पुनर्धनम् भविष्यति पुनर्धनम् असौ मया हतः शत्रुः असौ मया हतः शत्रुः हनिष्ये चापरानपि अनिष्ये चापरानपि ईश्वरोऽहमहं भोगी ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्ये यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः मोहजालसमावृताः प्रसक्ताः कामभोगेषु प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च पतन्ति नरकेषु च आत्मसंभावितास्तब्धाः आत्मसंभावितास्तब्धाः धनमानमदान्विताः धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पम् अहङ्कारं बलं दर्पम् कामं क्रोधं च संश्रिताः कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः
प्रद्विषन्तोऽभ्यसूयकाः तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि माम प्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येदम् द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादेतत्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति पराङ्गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न पराङ्गतिम् तस्माच्छास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तम् कर्म कर्तुमिहार्हसि ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसंपद्विभागयोगो नाम षोडशोऽध्यायः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ